पापीयान् भवति सहस्रावर्तनाद्यञ्जयि काममधीते तन्तमनयेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यान्न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यस्साध्य समिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग् ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निधौ वाजत्वा सिद्धमन्त्रो भवति महाविघ्ना आत्रमुच्यते महादोषा आत्रमुच्यते महाप्रत्यवाया आत्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषत्। ॐ शान्तिः शान्तिः शान्तिः। गणानां त्वा गणानां गणपतिं त्वा गणानां त्वा गणपतिं त्वा गणपतिं त्वा गणपतिगुं हवामहे गणपतिं त्वा गणपतिगुं हवामहे गणपतिगुं हवामहे गणपतिगुं हवामहे कविं हवामहे गणपतिगुं हवामहे कविं गणपतिमिति गणपतिं हवामहे कविगुं हवामहे कविं कवीनां कविगुं हवामहे कविं कवीनामुपमश्रवस्तमं उपमश्रवस्तमविद्युपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ज्येष्ठराजं ब्रह्मणो ब्रह्मणां ज्येष्ठराजं ब्रह्मणः ज्येष्ठराजमिति ज्येष्ठराजं ब्रह्मणो ब्रह्मणस्पते ब्रह्मणां ब्रह्मणस्पते ब्रह्मणस्पत आपते ब्रह्मणो ब्रह्मणस्पत आपते आनो न आपते पद आनः आनो न आनः शृण्वन् आनः शृण्वन् न शृण्वन्नो न शृण्वन् नोतिभिः शृण्वन्नो न शृण्वन्नोतिभिः शृण्वन्नोतिभिः सीदोतिभिः शृण्वन्नोतिभिः सीद ऊतिभिः सीदोतिभिः सीदसादनगुं सीदोतिभिः सीदसादनम् ऊतिभिरित्योतिभिः सीदसादनगुं सीदसादनं सादनमिति सादनम्। ॐ शान्तिः शान्तिः शान्तिः।